श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि लक्ष्मीनेत्रोत्पलश्रीसततपरिचयादेशसंवर्धमानः नाभीनाळीकरिङ्खन् मधुकरपटली दत्तहस्तावलम्बः अस्माकं सम्पदोघानविरलतुलसीदामसञ्जातभूमा कालिन्दी कान्तिहारी कलयतु वपुषः कालिमा कैटभारेः। पुनः प्रायः मध्ये वर्षद्वयस्य विरामानन्तरम् इयं तत्त्वमुक्ता कलापकक्ष्या पुनः अनुवर्तमाना वर्तते इति महतः प्रमोदस्य स्थानम्। मध्ये कस्मात् कारणात् इयं कक्ष्या अप्रचालिता आसीत् इत्यत्र विशेषतः किमपि न वक्तुं शक्यते। केवलम् एतावन्मात्रं वक्तुं शक्यते यत् भगवत्सङ्कल्पः नासीत्, आचार्यसङ्कल्पः नासीत्। तेन विना तृणाग्रमपि न चलति इति खलु पूर्वतमाना मुक्तिः। इतः परं भगवतः कृपया, भगवद् रामानुजाचार्याणां कृपया, वेदान्ताचार्याणां कृपया, अस्मदाचार्याणाम् अनुग्रहेण च पुनः इयं कक्ष्या समारब्धा वर्तते। तेषाम् अनुग्रहेणैव आन्तं गच्छेत् इति दासोऽयं भावयति। इतः परं तत्र साक्षात् ग्रन्थस्य अध्ययने अवतरामः। அடியேன் சுவாமி ஒரே ஒரு நீங்க அனௌன்ஸ் பண்ணிடுங்க, இங்கிலீஷ்ல அனௌன்ஸ் பண்ணுங்க, கடைசியில இங்கிலீஷ்ல நான் சம்மரைஸ் பண்றேன்னு சொல்லிடுங்க. அது மட்டும் ஜனங்கள் தெரிஞ்சுக்கட்டும், இல்ல முதலே அவளுக்கு தெரியணும் என்ன ஆக போறது இந்த கிளாஸ்ல அப்படின்னு. So earlier when we started the Muktā Kalāpaḥ class, it was thought that we will have one class in Sanskrit medium and have the same class in English medium subsequently. So that continued for some time, but it was found that it was a little bit difficult to handle due to paucity of time and certain other issues like that. So now, as per the discussions held with the organizers, Sriman Krishna Kashyap and others, the format that we have decided upon now is that about 40 or 45 minutes will be devoted to the explanation of the shloka in Sanskrit, and the remaining 15 minutes will be devoted to the explanation of the same shloka in English in a summarized manner. Of course, all the nuances of the shloka or of the philosophy that is being propounded cannot be explained in English without knowledge of the technical terminology in about 15 minutes. So what we will try to do is explain the gist of the shloka. So what is the apparent view, that is the Purvapaksha, and what is the conclusive view, that is the Siddhanta, as the case may be, or if it is purely propounding of the concepts of the philosophy, that will also be done in about 15 to 20 minutes. So this will be the format in which it is proposed to continue the class hereafter. And I hope it will be beneficial to people who are not familiar with Sanskrit language or the basics of the Shastras. So we will continue in this format. Hopefully, by the grace of God, it will continue and reach its logical conclusion. So with these words, I begin the exposition of the 10th shloka.
This was the shloka. Half of it was explained in the previous class, which was held nearly or more than 2 years ago. So as I just mentioned in Sanskrit, the simple reason for discontinuing the classes was that the grace of God or the Sankalpa of the Lord was not there. And now that they have restarted, I think the Sankalpa of the Lord has once again happened that it should continue. And hopefully by the grace of the Supreme Lord and the Acharyas, it will continue. Idanim Dashama Shlokasya Purvardhe Vidyamanaha Purvapakshah Purvam Anuditaha Tathapi Punaha Ekavaram Anudya Agrima Vicharane Vakshyami Tachonye Tasya Vrittihi Kathamiva Ghatate Tadvishishte Tu Vrittau Swadharatva Prasangaha Tataiha Nagunaha Napi Dharmi Ityayuktam Tadvrittir Dharmi Matre Nabhavati Tatayevasya Tachonyatataha Noktau Doshau Swadhivag Vihatiritarata Tadvadanye Pijalpaha Asmin Loke Yada Vayam Shastravangmayam Pashyamaha Tatra Ayamamshaha Atyanta Pradhanaha Bhavati Shastreshu Sarvatra Dharma Dharmi Bhavaha Athava Guna Guni Bhavaha Loke Astiva Nava Darshanikeshu Vishishtadvaita Siddhantinaha Dvaitinaha Tarkikaha Vaiyakaranaha Mimamsakaha Sankhyaha Yogaha Ete Sarvepi Dharma Dharmi Bhavam Angikuranti Astika Darshaneshu Advaita Vedantinaha Kevalam Dharma Dharmi Bhavam Nirakuranti Yadyapi Sankhyaha api Dharma Dharmi Bhavam Nirakuranti Sankhyaha Advaitinascha Dharma Dharmi Bhavam Nirakuranti Yadyapi Sankhyaha Gunatrayam Angikuranti Sattvam Rajaha Tamaha iti Athapi taihi Gunatraya Vishishta Prakritihi iti na uchyate Gunatrayatmika Prakritihi iti uchyate Ityate Prakritihi Gunatraya Sahita iti na angikriyate apitu Gunatrayameva Prakritehe Svabhavaha athva Swarupam ityevam uchyate एवं गुणगुणी भावः यदा उच्यते तस्य अनुबन्धिनः एते सम्बन्धाः तथा आधाराधेय भावः इति विशेषण विशेष्य भावः इति कुतः चेत् एते सर्वेपि किञ्चिदिव साम्यम् आवहन्ति तथा गुणगुणी भावः इत्येतत् तत्र आधाराधेय भावः भवेदेव यथा श्वेतं पुस्तकम् अथवा श्वेतं कमलम् इति उच्यते अथवा रक्तं कमलम् इति उच्यते तदानीं रक्तरूपम् इति कमलस्य गुणः एवं रक्तरूपस्य आधारभूतमपि कमलम् अतः तत्र तयोः न केवलं गुणगुणिभावः वर्तते अपि तु आधाराधेयभावः अपि वर्तते एवं न केवलम् आधाराधेयभावः वर्तते अपि तु तत्र विशेषणविशेष्यभावः अपि वर्तते एवं गुणगुणिभावः नाङ्गीक्रियते चेत् आधाराधेयभावः अथवा आधाराधेयभावः नाङ्गीक्रियते चेत् गुणगुणिभावः अपि न भवति विशेषणविशेष्यभावः अपि न भवति कुतः विशेषणं नाम कश्चन असाधारणधर्मः इति स एव विशेषणम् इत्युच्यते अतः तत्र प्रधानतया आधाराधेयभावस्य उपरि एव एवं चर्चा वर्तते यदि तत्र आधाराधेयभावः नाङ्गीक्रियते गुणगुणिभावः अपि निराकृतो भवति विशेषणविशेष्यभावः अपि निराकृतो भवति एवं किञ्चिदिव दूरं गच्छामश्चेत् धर्मधर्मिभावः अपि निराकृतो अतः तत्र आधाराधेयभावस्य उपरि बौद्धाः कञ्चन प्रश्नम् उत्थापयन्ति कुतः इदं सर्वमपि धर्मधर्मिभावमपि नाङ्गीकुर्वन्ति गुणगुणिभावमपि नाङ्गीकुर्वन्ति गुणगुणिभावः धर्मधर्मिभावश्च
पर्याय इव अथवा तत्र आल्मोस्ट् पर्यायः इति वक्तुं शक्यते। अत एव अग्रे बुद्धिसरे आगच्छति एते वदन्ति लोके धर्मस्वभावो गुण इति विदितम्। तत्र बुद्धिसरे आगच्छति लोके धर्मस्वभावः गुणः इति। तस्मात् कारणात् आधाराधेय भावः इति अत्यन्तप्रधानः कश्चन प्रमेयः। एकः पदार्थः आधेयः भवेत् चेत् किम्, आधारो भवेत् चेत् कीदृशः। यथा इदानीं घटवते भूतलम् इति उच्यते अथवा भूतले घटः इति उच्यते सहजप्रयोगः। घटवद्भूतलम् इति विशेषतः संस्कृतभाषायामेव प्रयोगः, न तु देशभाषासु। यद्यपि घट उळ्ळद्दु भूतल, घटत्ते उळैत्तानद् निरं नलम् इति तरै इत्यादि उच्यते, तमिळ् भाषायामपि उच्यते, संस्कृत कन्नड कर्नाटक भाषायामपि उच्यते, परन्तु न सः स्वरसः प्रयोगः। भूतले घटः इत्येव स्वरसः प्रयोगः सर्वेषु सर्वासु देशभाषासु अपि प्रसिद्धः। एवञ्च प्रकृते तत्र तादृश आधाराधेयभावः न वास्तवः इति बौद्धानाम् आक्षेपः। कथं न वास्तवः इति प्रश्नः। तस्य उत्तरं तु एवं दीयते, तच्छून्ये तस्य दश तत्त्वोक्ताकलापे प्रथमे जडद्रव्यसरे दशमश्लोकः तच्छून्ये तस्य वृत्तिः कथमिव घटते तद्विशिष्टे तु वृत्तौ स्वाधारत्वं प्रसङ्गः। भूतले घटोऽस्ति इति प्रसिद्धः प्रयोगः इति प्रसिद्धः अनुभवश्च, परन्तु बौद्धैः कश्चन विचित्रः प्रश्नः उत्थाप्यते। भूतले घटोऽस्ति इति उच्यते खलु, घटविशिष्टे भूतले घटोऽस्ति वा घटरहिते भूतले घटोऽस्ति वा प्रश्नः क्रियते। तत्र आपाततः दर्शने तावत् अयं प्रश्नः असम्बद्धः एव प्रतिभाति, परन्तु तत्र प्रश्नः यदा क्रियते तदानीं तस्य उत्तरं देयमेव, अथवा प्रश्नस्य अनुचितत्वं वा असम्बद्धत्वं वा निरूपणीयम्। परन्तु प्रश्नः क्रियते, उत्तरं तु दातव्यम्। तत्र प्रश्नः कः, घटविशिष्टे भूतले घटः अस्ति वा घटरहिते भूतले घटः अस्ति वा। कुतः एवं प्रश्नः क्रियते भवद्भिः, प्रश्नः एव असम्बद्धः खलु इति प्रश्नः क्रियते चेत् इति प्रश्नः क्रियते चेत् तदानीं ते बहुधा तस्य समर्थनम् एवं कुर्वन्ति। किमिति, इदानीं गोत्वं गोः धर्मः इति उच्यते। गोत्वं गोः धर्मः इति उच्यते चेत् गौः इति धर्मी, गोत्वम् इति धर्मः इति वर्तते। अयं तु सहजतया ज्ञातव्यः, सर्वैरपि ज्ञातुं शक्यते सुलभतया, तत्र बहुधा क्लेशः कोऽपि नास्ति। गोत्वम् इति उच्यते चेत् गवि विद्यमानः असाधारणधर्मः गोत्वम् इति उच्यते। अतः गोत्वं धर्मः, गौः धर्मी। इदानीं गोत्वम् इति यदा उच्यते सः धर्मः गोत्वशून्ये वर्तते वा गोत्वविशिष्टे वर्तते वा इति प्रश्नः अवश्यम् उत्तरयितव्यः। तत्र अथवा घटविशिष्टे भूतले घटोऽस्ति वा घटशून्ये भूतले घटोऽस्ति वा इति धर्मः यः कोऽपि भवितुमर्हति, धर्मी यः कोऽपि भवितुमर्हति। प्रश्नः तत्र सार्वजनीनः। तदानीं गोत्ररहिते अथवा गोत्वशून्ये गवि गोत्वं वर्तते इति उच्यते चेत् तत्र व्याघातदोषः। व्याघातदोषः इत्येतत् कोऽर्थः, स्ववचनविरोधः व्याघातः। कुतः, इट्स् अ पैराडॉक्सिकल स्टेटमेंट इति आंग्लभाषायाम् उच्यते। गोत्वशून्ये गोत्वं वर्तते अथवा घटशून्ये भूतले घटोऽस्ति
घटरहिते भूतले घटोऽस्ति इति उच्यते चेत् सः परस्परविरुद्ध प्रतिपादकं वाक्यं भवति तत्। गोत्वशून्यम् इति यदा उच्यते तदानीं तत्र गोत्वं न भवितुमर्हति। घटशून्ये भूतले घटः भवितुमर्हति चेत् न। घटशून्यम् इति यदा उच्यते तदानीं पुनः तत्र घटः न भवितुमर्हति। अतः परस्परविरुद्धार्थप्रतिपादकं वाक्यं तद्भवति। तदानीं तद्वाक्यमेव तत्र अप्रामाणिकं भवति। योग्यता तत्र एकेन वाक्येन अर्थबोधः जायेत चेत् तत्र आकाङ्क्षा, योग्यता, सन्निधिः, तात्पर्यम् इत्येतत् सर्वं वाक्यार्थज्ञानहेतुः इति न्यायशास्त्रे उच्यते। सर्वेषां शास्त्राणां तदन्वेति। घटशून्ये भूतले घटः अस्ति इति यदि उच्यते तदानीं तत्र व्याघातदोषः स्पष्टः। अतः सः विकल्पः न साधीयान्। तर्हि अवशिष्टः विकल्पः कः? घटविशिष्टे भूतले घटोऽस्ति। घटविशिष्टे भूतले घटोऽस्ति इति उच्यते चेत् को दोषः? तत्र स्वाधारत्वम् इति दोषः। इति एकः दोषः, नैके दोषाः सम्भवन्ति। कथमिति चेत् एकस्मिन् वाक्ये उद्देश्यविधेयभावः इति उच्यते। सर्वस्मिन्नपि वाक्ये उद्देश्यविधेयभावः इति कश्चन भवति। ज्ञातं सत् यत् ज्ञाप्यते तदुद्देश्यम्, अज्ञातं सत् यत् ज्ञाप्यते तत् सः विधेयः। यथा इदानीं रामः वनं गच्छति इति एकं वाक्यं सुलभं साधारणं च वर्तते। तत्र रामः नाम कश्चित् पूर्वमेव ज्ञातश्चेत् तदानीं रामः वनं गतवान्, रामः वनं गच्छति इत्यादि वक्तुं शक्यते। इति चेत् रामः इति कश्चित् पूर्वमेव ज्ञातः, तादृशः रामः वनं गच्छति इत्यंशः न ज्ञातः इति रामम् उद्दिश्य वनगमनं विधीयते। रामः इत्यंशः उद्देश्यभागं द्योतयति। वनं गच्छति इति वनगमनं विधेयभागः सः अज्ञातभागः, सः विधेयः इत्युच्यते। रामम् उद्दिश्य वनगमनं विधीयते अस्मिन् वाक्ये चेत् कोऽर्थः? रामः इति त्वया यः ज्ञातपूर्वः सः वनं गतवान् इति तस्मिन् वनगमनं विधीयते चेत् कोऽर्थः? सः वनं गतवान् इत्यज्ञातांशः ज्ञापितः भवति अनेन वाक्येन। एवं सर्वस्मिन्नपि वाक्ये उद्देश्यविधेयभावः भवत्येव। यदि कस्मिंश्चित् वाक्ये उद्देश्यविधेयभावः न भवति तर्हि सः तत् वाक्यमेव न भवति। यथा गौरश्वः पुरुषो हस्ति इति वाक्यं न प्रमाणम् इति उच्यते। गौः अश्वः पुरुषः हस्ति, आकाङ्क्षा इत्यादीनाम् अभावात् चेत् अयमपि अंशः तत्र अन्तर्गच्छति। उद्देश्यविधेयभावो नास्ति। उद्देश्यांशः कः, विधेयांशः कः अस्माभिः न ज्ञातुं शक्यते। अतः तत्र इदं वाक्यमेव न भवति। अथवा अमराः, निर्जराः, देवाः, त्रिदशाः, विबुधाः, सुराः, इदं वाक्यं न भवति, पर्यायशब्दानां पठनं भवति। तद्वदेव घटविशिष्टे भूतले घटः अस्ति इति उच्यते चेत् घटविशिष्टे भूतले इत्यंश इत्यनेन भागेनैव भूतले घटः अस्ति इति ज्ञापितः भवति। पुनः तत्र घटो अस्ति इति चेत् तत्र पुनरुक्त्यादिदोषसम्भवः इति अपरो दोषः। प्रधानदोषः कः इत्युक्ते घटविशिष्टे भूतले घटः अस्ति चेत् भूतलं नाम अत्र घटविशिष्टत्वेन रूपेण ज्ञायते। घटविशिष्टत्वेन ज्ञायमाने भूतले घटः अस्ति इति यदि उच्यते तदानीं तत्र घटस्य घट एव आधारः इत्येवम् उक्तं भवति। घटस्य घटः आधारः न भवितुमर्हति। घटस्य भूतलमेव आधारः भवितुमर्हति। घटस्य घटः आधारः न भवितुमर्हति।
यद्यपि न्यायशास्त्रे अभेदसम्बन्धेन घटे घटोऽस्ति इति शब्दः इति प्रयोगः वर्तते, सर्वोऽपि पदार्थः स्वस्मिन् अभेदसम्बन्धेन वर्तते इति सविचारः अन्यः, सः अतीव गहनो विचारः प्रकृते प्रस्तुतः। परन्तु वास्तवतया उच्यते चेत् तत्र घटविशिष्टे भूतले घटः अस्ति इति उच्यते चेत् तदानीं तत्र स्वाधारत्वम् इति दोषः। घटरहिते भूतले घटः अस्ति इति उच्यते चेत् व्याघातः अथवा स्ववचनविरोधः। एवञ्च अनेनैव न्यायेन यत्र यत्र गुणगुणिभावः वा आधाराधेयभावः वा वर्तते सर्वत्रापि अयमेव दोषः प्रसजति। यथा श्वेतम् अथवा रक्तं कमलम् इति उच्यते। तदानीं रक्तविशिष्टे कमले रक्तः वर्तते वा, रक्तरहिते कमले रक्तः वर्तते वा इति प्रश्नः क्रियते चेत् रक्तरहिते कमले रक्तः वर्तते इति व्याघातः, व्याघात दोषविशिष्टं वाक्यम्। रक्तविशिष्टे कमले रक्तः वर्तते इति उच्यते चेत् तदानीं पुनः स्वाधारत्व दोषः। एवं उद्देश्य विधेय भाव रहितमिदं वाक्यं भवति। रक्तविशिष्टे कमले रक्तः वर्तते। अतः द्वेधापि दोषस्य सद्भावात् गुणगुणिभावः इत्येवं अंशेव असाधीयः। अतः गुणगुणिभावः अथवा आधाराधेयभावः धर्मधर्मिभावः सर्वोऽपि तत्र अपगच्छति इति। अतः किमुच्यते अत्र पंक्तिं पश्यन्तु। तच्छून्ये तस्य वृत्तिः कथमिव घटते। घटरहिते भूतले घटः अस्ति इति घटशून्य तच्छून्ये इति तच्छब्देन घटस्य परामर्शः क्रियते चेत् घटशून्ये घटस्य वृत्तिः कथमिव घटते। घटशून्ये भूतले घटोऽस्ति इति वाक्यं न घटते। तत्र स्पष्टतः स्ववचनविरोधः प्रतिभाति। तद्विशिष्टे तु वृत्तौ स्वाधारत्वं प्रसङ्गः। घटविशिष्टे भूतले घटः अस्ति इति उच्यते चेत् घटस्य घटाधारत्वं प्रसङ्गः। एवं सर्वेष्वपि आधाराधेयभावस्थलेषु सर्वेष्वपि गुणगुणिभावविशिष्टस्थलेषु सर्वेष्वपि अनयोर्दोषयोः सद्भावात् तत्र तत इह न गुणः नापि धर्मी। गुणगुणिभावः अथवा आधाराधेयभावः इति इदं सर्वं मया पूर्वमेव उक्तं। किञ्चिदिव साम्यमापन्नम्। एते सम्बन्धाः अत्यन्त साम्यावः। गुणगुणिभावः, धर्मधर्मिभावः अपि च आधाराधेयभावः इत्येतादृश धर्माः सर्वे परस्पर साम्यावहाः। सर्वत्रापि एतादृश विकल्पस्य संभवात् उभयथापि दोषस्य सद्भावात् तत्र आधाराधेयभाव एव अप्रामाणिकः इति बौद्धानां यः पक्षः इति अयुक्तम्। एतादृश आक्षेपः न साधीयान्। कुतः? इति अयुक्तम् इति सिद्धान्तभागः। कुतः? तद्वृत्तिर्धर्ममात्रे न भवति तत एवास्य तच्छून्यतातः मोक्तौ दोषौ स्वधीवाग्विहतिः इतरथा तद्वदन्येऽपि जल्पाः इति अयुक्तम्। एवं रीत्या यः प्रश्नः बौद्धैः क्रियते सः प्रश्नः न युज्यते। कुतः न युज्यते इति प्रश्नः। प्रश्नस्य एवम् उत्तरं तत्र घटविशिष्टे भूतले घटः अस्ति इत्यपि न उच्यते।
घटरहिते भूतले घटः अस्ति इत्यपि न युज्यते। कुतः इति चेत् शब्दप्रयोगः किमनुसृत्य भवति? अस्माकं ज्ञानम् अनुसृत्य भवति। यथा अत्र घटो अस्ति अथवा अत्र कणकयन्त्रं वर्तते, अत्र इदं वर्तते, तत्र तद् वर्तते इत्यादि शब्दप्रयोगाः कदा भवन्ति? यदा अस्माकं ज्ञानं तस्य विषये भवति तदानीं तदनुगुणः शब्दप्रयोगः। प्रकृते कश्चित् भूतलस्य उपरि घटं पश्यति। यदा भूतलस्य उपरि घटं पश्यति तदानीं सः वदति भूतले घटो अस्ति इति वदति। भूतलस्य उपरि घटः, भूतलोपरि घटज्ञानं तस्य यज्जातं सः प्रमात्मको, तत् प्रमात्मकं वा भ्रमात्मकं वा इति प्रश्नः क्रियते चेत् तत् प्रमात्मकमेव। कुतः? प्रमात्मकज्ञानस्य यल्लक्षणं तत् तत्र वर्तते। तद्वति तत्प्रकारकानुभवो यथार्थः इति। यथार्थज्ञानस्य किं लक्षणं? तद्वति तत्प्रकारकानुभवः यथार्थः। घटवति घटप्रकारकः अनुभवः यथार्थः। यत्र यद्वर्तते तत्र तद् इति ज्ञानं यदि भवति तदानीं तत्र सः यथार्थज्ञानं भवति। एवञ्च भूतले घटं पश्यति, घटो अस्ति इति वदति। तदानीं तदनुगुणशब्दप्रयोगः कः? भूतले घटोऽस्ति। तदानीं प्रश्नः क्रियते चेत् भवता भूतलविशिष्टे घटविशिष्टे भूतले घटोऽस्ति इति ज्ञानम् अवाप्तं वा, घटरहिते भूतले घटोऽस्ति इति ज्ञानम् अवाप्तं वा इति चेत् कोपः आगच्छति। कुतः? असम्बद्धः अयं प्रश्नः। यद्यपि पूर्वं प्रश्नः यदा कृतः तदानीम् अत्यन्तसम्बद्ध इव प्रश्नः इव अभासत्, परन्तु यदा तत्र इदं ज्ञानम् इदम् अयं शब्दप्रयोगः भूतले घटो अस्ति इति शब्दप्रयोगः अस्माकं भूतले घटज्ञानम् अनुसृत्य आगतः इति उच्यते, तदानीम् अयम् अत्यन्तप्रामाणिकः, इदं ज्ञानम् अत्यन्तप्रामाणिकम्। अत्र न कापि अनुपपत्तिः कस्मादपि कस्यापि दृष्ट्या अथवा कस्यापि दृष्ट्या अयं न अप्रामाणिकः, सर्वथा प्रामाणिकः। कुतः? भूतले घटः अस्ति, सहजतया प्रयोगः भवति, सहजतया दर्शनं भवति, तदनुगुणतया सहजतया प्रयोगः भवति। एवञ्च तत्र तद्वृत्तिर्धर्मी मात्रे, धर्मी कः? अत्र भूतलं धर्मी, घटः धर्मः, धर्मी मात्रे केवल भूतले, भूतले घटः अस्ति यत्र कार्मपद्ये वर्तते उच्यताम्। अतः तत्र भूतले घटोऽस्ति, कमले रक्तरूपं वर्तते, अथवा तत्र गवि श्वेतरूपं वर्तते। एवं लोके असंख्याताः व्यवहाराः भवन्ति। एते सर्वेपि व्यवहाराः प्रामाणिकाः। एतादृशज्ञानं भ्रमात्मकम् इत्यपि न वक्तुं शक्यते। कुतः? किञ्चन ज्ञानं भ्रमात्मकं भवेत् चेत् तस्य अनन्तरकाले बाधः भवेत्। भूतले घटः अस्ति इति पश्यति, भूतले अस्ति इति घटः अस्ति इति वदति, तत्र गच्छति, भूतले घटम् अवाप्नोति, तन्नयति, जलाहरणादिकं करोति, यद्भवितव्यं तत्सर्वं भवति। अतः भूतले घटोऽस्ति इति ज्ञानस्य कुत्रापि यदा घटः तत्र वर्तते तदानीं भूतले घटोऽस्ति इति ज्ञानम् आगच्छति चेत् तस्य बाधः कदापि भवति वा? न कदापि भवति। एवं कमले रक्तरूपं वर्तते इति ज्ञानं भवति चेत् कदापि तस्य बाधः भवति वा? न भवति। अतः धर्मधर्मीभावः वस्त्वनुगुणः, तदनुगुणशब्दप्रयोगश्च वस्त्वनुगुणः। तत्र न कोऽपि दोषः आपादयितुं शक्यः। लोके सर्वत्रापि न किमपि तत्र एकं वस्तु वर्तते यत्र धर्मधर्मीभावः नास्ति। अतएव विशिष्टाद्वैतसिद्धान्ते सर्वं सविशेषम्
लोके सर्वमपि वस्तु किञ्चित् विशिष्टमेव भवति। न कदापि कथमपि कुत्रापि निर्विशेषस्य वस्तुनः सिद्धिः इत्येव तत्र विभाष्ये महासिद्धान्ते विस्तरेण सयुक्ति साधारं प्रतिपाद्यते। एवञ्च प्रकृते तद्वृत्तिः धर्मिमात्रे केवल धर्मिणी इत्येतत् भूतले घटः अस्ति, कमले रक्तरूपं वर्तते, अन्यत्र गविश्वेतरूपं वा कपिलरूपं वा रक्तरूपं वा किञ्चित् वर्तते इति तावन्मात्रं। श्वेतरूपविशिष्टे गविश्वेतं वा श्वेतः वर्तते वा, श्वेतरूपरहिते गवि श्वेतः वर्तते वा, नो न। एवं रीत्या कदापि तत्र विचारः अथवा ज्ञानं वा शब्दप्रयोगो वा न केनापि क्रियते। अतएव उच्यते तद्वृत्तिर्धर्मिमात्रे न भवति तत एव अस्य तच्छून्यतातः। तस्मात् मोक्तौ दोषौ। तस्मात् पूर्वमुक्तं खलु घटरहिते भूतले घटोऽस्ति इति उच्यते चेत् स्ववचनविरोधः, घटविशिष्टे भूतले घटोऽस्ति इति उच्यते चेत् स्वाधारत्वदोषः इति। उभयोरपि दोषयोः तत्र लेशतोपि प्रसक्तिः नास्ति। यदि एवं नाङ्गीक्रियते तदानीं स्वधीवाग्विहतिः, तदेव मया उक्तं पूर्वमेव। यदि एवं नाङ्गीक्रियते स्वधीवाग्विहतिः, यथा इदानीं बौद्धैः इदानीं प्रश्नः क्रियते खलु, अयं प्रश्नः प्रामाणिको वा न वा, अथवा अस्माभिः यद् वचनमुच्यते तत्र प्रामाणिकत्वम् अस्ति न वा इति प्रश्नः भवति। इदानीं बौद्धैः स्ववचने मम वचसि प्रामाणिकत्वं वर्तते इति उच्यते न वा? यदि मम मनसि मम वचसि प्रामाणिकत्वं वर्तते इति अङ्गीक्रियते तदानीं वचः इति तत्र धर्मी भवति, आधारः भवति। प्रामाणिकत्वम् इति धर्मः भवति, आधेयः भवति। तदानीं वचसि प्रामाणिकत्वं वर्तते इति अङ्गीक्रियते चेत् तदानीं भवतां यः सिद्धान्तः आधाराधेय भावो नासीत् स एव अपगतः। वचसि प्रामाणिकत्वं नास्ति इत्येतत् वास्तवम् इति उच्यते चेत् तदानीमपि भवतां वचसः विरोधः, भवतां वचसः अपि स्ववचनविरोधः भवति, भवतां ज्ञानस्यापि स्वेनैव विरोधः भवति। अतः सर्वथा सर्वे व्यवहाराः उत्क्रान्ताः भवेयुः। लोके धर्मधर्मिभावो वा आधाराधेयभावो वा नाङ्गीक्रियते चेत् सर्वेऽपि वादाः तत्र निरस्तप्रायाः भवन्ति। अत एव तद्वदन्येऽपि जल्पाः। अतः अस्य विचारस्य तत्र संग्रहः कथं भवति इति चेत् पूर्वं बौद्धानाम् अयम् आक्षेपः भूतले घटः अस्ति इति आधाराधेयभाव प्रतिपादकं किञ्चित् वाक्यं। तत्र भूतल घटरहिते भूतले घटोऽस्ति वा, घटसहिते भूतले घटोऽस्ति वा? घटरहिते भूतले घटोऽस्ति चेत् व्याहतार्थप्रतिपादकं भवति वाक्यं, पैराडॉक्सिकल स्टेटमेंट। घटविशिष्टे भूतले घटः अस्ति इति उच्यते चेत् तदानीं तत्र स्वाधारत्वम् इति एकः दोषः, उद्देश्यविधेयभावाभावः इति अपरो दोषः। अतः द्वेधापि दोषसद्भावात् कुत्रापि आधाराधेयभाव एव न समर्थनीयो भवति। अस्य उत्तरं बहु समीचीनतया आचार्यवर्यैः वेदान्ताचार्यैः क्रियते। तथा नास्ति। अस्य एतादृश प्रश्नकरणमेव असमीचीनं। कुतः भूतले घटः अस्ति इत्येवमेव सर्वस्यापि अनुभवः तदनुगुणः शब्दप्रयोगश्च। अतः भवदुक्तयोः दोषयोः लेशतोपि अवकाशः नास्ति। यदि आधाराधेयभाव एव भवता नाङ्गीक्रियते तदानीं भवतः वाचि एव विरोधः भवति। भवतः ज्ञानं यत् भवति तदपि विरुद्धं, परस्परविरुद्धार्थं भवति। अतः
एवं तदनुसृत्य ये जल्पाः भवद्भिः क्रियन्ते ते सर्वेपि जल्पाः तत्र निरर्थकाः एवं तत्र निष्प्रयोजकाः च भवन्ति। अतः आधाराधेय भावः सर्वथा समर्थनीयः इति तत्र सारांशः। श्लोकः एवं भवति। तच्छून्ये तस्य वृत्तिः कथमिव घटते तद्विशिष्टे तु वृत्तौ स्वाधारत्वप्रसङ्गस्ततैह न गुणो नापि धर्मीत्ययुक्तम्। तद्वृत्तिर्धर्मिमात्रे न भवति ततएवास्य तच्छून्यतातः नोक्तौ दोषौ स्वधीवाग्विहतिरितरथा तद्वदन्येऽपि जल्पाः। अत्र आङ्ग्लभाषया यथाशक्ति अहं तस्य अनुवादं करोमि। The aspect of substrate and substratum are attribute and attributed. This concept is one of the most important concepts in the field of Indian philosophy. This is known as Guna Guni Bhava or Adharadheya Bhava or Visheshna Vishesha Bhava, with minor difference of meaning, minor shades of difference, or difference in the shades of the meaning. So when we say a red lotus, it means the red color is the attribute of the lotus. It also means that red color is the locus. Lotus is the locus of the red color, which exists in the lotus. So this is known as Adharadheya. And when you say the red lotus, it also means Dharmadharmi Bhava, because the attribute or Gunaguni Bhava, the attribute is the red color and the attributed or the substrate is the lotus. So in all our transactions, whether it is in the form of words or all the cognitions that we get, there is not a single instance where you don't have this Adhara Adheya Bhava or Gunaguni Bhava. When the Gunaguni Bhava is not involved or Adhara Adheya Bhava is not involved or Visheshna Vishesha Bhava is not. So in all our cognitions, in all our Shabda Prayoga, that is the words, we have this aspect of attribute which is definitely touched upon, knowingly or unknowingly. This is the first aspect. This is not accepted by the Buddhists, and also, of course, Advaitins don't accept. And among the Astika Darshanas, and the Sankhyas don't accept this aspect. They don't accept the Gunaguni Bhava. Though they call the Sattva, Rajas, and Tamas as the Gunas, they don't say they exist in the Prakriti. They say they are of the form of Prakriti. These are all the nuances that we have to understand. Now, the Buddhists raise an objection in this regard. They say, of course, in English, when you word it, it has a totally different connotation. Whereas in Sanskrit, it is not so. So you have to be very careful when you understand this, because in English, the question itself may seem to be incongruent. So in Sanskrit, we say, Ghata Rahite Bhutale Ghataha Astiva. But in English, you cannot say that. You have to say, does the part exist on the floor that is devoid of the part? Actually, in English language, it is such that you cannot frame this question properly at all. So when you come to English language, it's very, very difficult to explain or make people understand, because the objection itself becomes invalid due to the vagaries of English language. So does the part exist on the floor, which is devoid of the part? Or does the part exist on the floor that contains the part? This is the literal translation of the question raised by the Buddhists. So in English, as I said, it may seem it's a totally incongruent. Both are incongruent, or the question itself is incongruent. In Sanskrit, it makes some sense, at least apparent.
So you cannot say the part exists on the floor that is devoid of the part, because it becomes a paradoxical statement, or it's a statement that is mentioning something that is mutually opposed. So part cannot exist on the floor which is devoid of the part. Therefore, that option is done away with. And at the same time, you cannot say the part exists on the floor that contains the part, because it means the fallacy called swadharatva. Part exists in an entity that contains the part. If you say, it suffices to say that the part is the substrate of the part itself. So, since both the possible options are invalid, the Buddhists put forth an argument saying that there cannot be a relationship called adharadhe bhava, substrate and substratum, the relationship of substrate and substratum, similarly attribute and attributed, or all other such relationships. So there can never be dharma-dharmi bhava. One entity cannot be an attribute and another cannot be the attributed. There is no such relationship at all. This is the objection raised by the Buddhists. The answer given by the Vedikas, and those who accept the dharma-dharmi bhava, they say that tad-vrittir dharmi matre. We say this much only. The part exists on the floor. That's all. Because that is how we cognize things. We see, when I come here and see there is a part on the floor, I say the part exists on the floor. It's as simple as that. Neither do I say the part exists on a floor that consists of a part, nor do I say the part exists on the floor that is devoid of the part. Because that type of cognition does not arise in the human being. Since that type of cognition does not arise, even the sentence that conveys that meaning is not used, or it is not mentioned. Tarsha Vakya Prayoga is not. So the objection of the Buddhists is warded away by saying both the options given by Buddhists are invalid, because we just say, we cognize, and accordingly we say there is a part on the floor. It's as simple as that. And therefore, the two objections raised, that is, saying that if you say the part exists on the floor which is devoid of the part, it is paradoxical. That objection also is invalid. And it will give rise to the swadharatva, it becoming its own substrate. When you say the part exists on the floor that contains the part, that is also not valid. So both the objections are invalid and untenable. On the other hand, if you don't accept guna-guni bhava or adharadhe bhava or dharma-dharmi bhava, all the usages in this world will go haywire. And even you cannot establish your own siddhanta in any manner. Therefore, you have to rest such type of objections and go with the popular meanings that are in concordance with our experiences or cognition. Even a small child will know that when you say red lotus, there is red color in the lotus. That means red color is different and lotus is different. Of course, in Nyaya Shastra, we call the relationship between the guna and guni as samavaya. In Vishishtadvaita Siddhanta, we call it as apratak siddhi sambandha. And it is very beautifully explained by a great philosopher. He says, they are separate but not separable. You cannot separate the red color from the lotus and show it. But of course, red color is different and lotus is different. That's why you say lotus has red color. When you say has, it means you are mentioning the adharadhe. Therefore, you cannot negate the existence of the relationship of attribute and attributed, or
substratum, or whatever you call it. So this is the summary of this shloka number 10. It deals with Adharadhe Bhava Samarthanam. So if there is any question, you can ask, otherwise you can continue. The questions can be asked in any language. Namaskaram, Swami. One announcement I want to make for people. Yeah. I sent an email with an attachment called Substance Attribute Relationship. This is actually about 10 pages written by one of my gurus, Sri SMS Chari, in English. In his English book known as Fundamentals of Vishishtadvaita, which is actually a summary of Tattva Muktā Kalāpaḥ. So the substance attribute relationship article in English would be very valuable for all of you to read. Just wanted to remind you, that's all. So we'll conclude with the Mangala Shloka. Kavitarkika Simhaya Kalyana Gunashaline Srimate Venkateshaya Vedanta Gurave Namaha.